अथ श्री दुर्गा सप्तशती प्रथमचरित्र। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानं खड्गं चक्रगदेषु चापपरिघान् शूलम्भुसुण्डीं शिरः शङ्खं सन्धततीं करैष्टिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपितेकरौ कमलजोहं तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामयि तदुत्पत्तिं विस्तरार्गततो मम महामायानुभाव्येन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूः समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजा पुत्राणि वौरसान् बभूवुशत्रवो भूपा कोला विद्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरभिसतैर्युद्धे कोला विध्वंसिभिक्षितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैः दुर्बलश्च दुरात्मभिः कोशो बलं चापकृतं तत्तापि स्वपुरे ततः ततो मृगया व्याजेन कृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स तत्राष्टममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतस्य विचरंस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्ता तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृस्तैस्तैरतद्वृद्धैः धर्मतः पाल्यते न वा न जाने स प्रधानो मे सूरकस्ति सदा मदः मम वैरिवसंज्ञातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवन्त्यद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सोऽति दुःखेन क्षयं कोसो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोकैव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकन्यवचस्तस्य भूपते प्रणयोदितं प्रत्युवाच सतं वैश्यप्रश्चयावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योगमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तस्य धनलोभादसाधुभिः विहीनस्य धनेतारैः पुत्रैरादाय मेधनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः शोकं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेममक्षेमं किन्नु साम्प्रतं कथं ते किन्नु सद्वृत्तां दुर्वृत्ताः किन्नु मे सुताः राजोवाच यैर्निरस्तो भवां लुब्धैः पुत्रदारादिभिर्धनैः तेषि किं भवतः स्नेहमनुबध्नाति मानसं वैश्य उवाच एवमेतद्यथा प्राक् भवान् अस्मद्गतं वचः किं करोमि न बध्नाति मम रिष्टुरतां मनः यै सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्थं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वविबन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्तेष्वप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कदा काश्चिच्चक्रतुर्वैश्यपार्थिवौ
राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्यान्येष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैर्भुस्तैस्तदोजितः स्वजनेन च सन्त्यक्तस्तेषु कार्ती तथाप्यति एवमेष तथाकं च दावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयस्य महाभागयाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किन्तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्ततोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाच्छावचञ्चुषु कणमोक्षादृतान् मोहा पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्रसाभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामायाकरेश्चैषा तया सम्मोक्ष्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगते तच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किन्द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं स्तोतुमिच्छामि त्वत्तो ब्रह्मविदां वर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्येकार्णवीकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णो स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं तजनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसप्रभुः ब्रह्मोवाच त्वं स्वाका त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्थमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमस्यन्ते च सर्वदा विशिष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संकृतिरूपान्ते जगतोश्च जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोघा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं स्त्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिस्त्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिणी चापिणी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेषः सौम्येभ्यस्त्वति सुन्दरी
परापराणां परमात्ममेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसत्त्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगष्टष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावसंनीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुशरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैस्वैरुदारैर्देवि संस्तुता मोहयैतो दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधस्य क्रियतामस्य हन्तुमेतो महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्थाय निगन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शनेतस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेहि शयनात् ततः सददृशे च तौ मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रकरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तो व्रियतामिति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टो मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धिकृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जगिन यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्य देव्यास्तु भूयश्चृणु वदामि ते ऐं ॐ अक्षष्टक्परशृङ्गदेशकुलसम्पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिञ्च जन्मजलजं खण्डां सुराभाजनं शूलं पाशसुदर्शने च तदतीं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषेसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेश गरुडध्वजौ यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशा कथयामासु देवाभिभवविस्तरं सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृता सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वक्कथितं सर्वममरारिविचेष्टितं शरणं वः प्रपन्नास्मो वधस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽधिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तश्चैक्यं समगच्छत अतीव तेजसकूटं ज्वलन्तमिव पर्वतं तदृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेज सर्वदेव शरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा यदभूच्छाम्भवं तेजस्तेनाजायत तन्मुखं यां येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरो नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदुङ्गुल्योर्कतेजसा पशूनां च कराङ्गुल्यकौबेरेण च नासिका तस्यास्तु दन्ता सम्भूता प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्धियोस्तेजश्रवणावनिलस्य च
अन्येषां चैव देवानां सम्भवस्तेजसां शिव ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुतासनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिसादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमो दण्डं वासं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तश्चाश्चर्म च निर्मलं क्षीरोदश्चामलङ्कारमचरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरो विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अष्टाण्यनेकरूपाणि तथा भेज्यं च दंसनम् अम्लानपङ्कजां मालां शिरःशिरसि चापराम् अदतज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददापशून्यं सुरया पानपात्रं धनाधिपः शेषस्य सर्वनागेशो महामणिविभूषितं नागकारं ददौ तस्यै दत्तेयौ पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननातोच्छैः साट्टकासं मुहुर्मुहुः तस्यान्नादेन घोरेण कृष्णमापूरितं नभः अमायतातिमगता प्रतिशब्दो महानभूत् चक्षुभुः सकलालोकाः समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामूचुसिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धा किल सैन्यास्ते समुत्थस्तुरुदायुधाः किमेतदिति क्रोधादा भाष्यमहिषासुरः आभ्यधावत तं शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा पादाक्रान्त्यानितभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्जानि स्वनेन तां दिशो भुजसकष्टेन समन्ताद्व्याप्य संस्थितां ततः प्रवृते युद्धं तया देव्यासुरद्विषां शस्तास्त्रै बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानी चिक्षुराक्ष्यो महासुरः युधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राक्ष्यो महासुरः अयुध्यतायुतानां च सकष्टेन महाकनुः पञ्चाशद्भिश्च नीतैरसिलो महासुरः अयुतानां शतैर्षड्भिर्बाष्कलो युधे रणे गजिबाजिसकष्टौघैरनेकैः परिवारितः वृतोरधानां कोच्चा च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुधैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसो रथनागकयैर्वृताः युधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपशक्ति केचित् पाशांस्तदा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरशिभिः मुमोचासुरदेहेषु शस्त्राण्यष्टानि चेश्वरी सोऽपि क्रुद्धो धृतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्व्यवहुतासनः निःश्वासान् मुमुचेयां च युध्यमानारणेऽम्बिका तयेव सद्यः सम्भूता गणाशतसहस्रशः युधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तो सुरगणान् देवी त्यक्त्युपबृंहिताः
अवादयन्त पटकान् गणाशङ्खांस्तथा परे मृदङ्गांश्च तदैवान्ये तस्मिन् योत्तमकोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च सततो निजघानमकासुरान् पातयामास चैवान्यान् घण्टास्वरविमोहितान् असुरान् भुवि पासेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथितानि पातेन गदया भुवि शैरते वेमुश्च केचिद्रुधिरं मुसलेन वृषं खताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरास्य रोखेण कृता केचिद्रणाचिरे शेनानुकारिण प्राणान् मुमुचुष्टिदशार्दनाः केषाञ्चिद्भागवच्छिन्ना छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नचङ्कास्त्वपरे पेतुरुर्व्यां महासुराः एकभाक्वक्षिचरणा केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिता कबन्धायुधुर्देव्या गृहीतपरमायुधाः ननु तुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः गबन्धाच्छिन्नशिरसः खड्गशक्तृष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरधनागास्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्र भूत्समकारिणः शोणितौघा महानद्यस्तद्यस्तत्र प्रसुष्टुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ने क्षयं यदा वह्निस्तृणदारुमहाचयं स च सिंहो महानादमुस्त्रुदन्धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति देव्या गणैस्तस्तैस्तत्र कृतं युद्धं महासुरैः यथैषां तु सुषुर्देवा पुष्पवृष्टिमुचो दिवि ॐ उद्यत्पानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धहिमां सुरत्नमुकुटां वन्देरविन्दस्थिताम् ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानी चिक्षुरः कोपाद्ययो योद्धुमथाम्बिकां स देवीं सरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः तस्य चित्वा ततो देवी लीलयैव शरोत्करान् जगानप्तुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेदद तनुःसद्योध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमागत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगानभुजे सव्ये देवीमप्यतिवेगवान् तस्या खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राकशूलं सकोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तच्छूलं स दधातेन नीतं स च महासुरः अते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगामगजारूढश्चामरस्थिदसार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाद्रुतं हुङ्काराभिगतां भूमौ पातयामास निष्प्रभाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि साच्छिनत् ततः सिंहः समुत्पद्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधे तेनोच्चैश्रिदसारिणा योध्यमानौ ततस्तौ तु तस्मान्नागान् महीङ्गतौ युधातेति संरब्धौ प्रकारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपच्य च मृगारिणा करप्रकारेण शिरश्चामरस्य पृथक् कृतम्
उदग्रस्य ऋणे देव्या शिलावृक्षादिभिर्घतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदा पातैश्चूर्णमाया सचोत्ततम् वाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्राः समुग्रवीर्यं च तथैव च महाकनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी पीडालस्यासिनात्कायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्नेयमक्षयम् एवं सञ्चीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् काञ्चित् तुण्डप्रकारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितान् शान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काञ्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चां चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महितस्य व्यसीद्यत लाङ्गूलेन हतश्चाब्धिप्लावयामास सर्वतः तुतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ताः शतसो निपेतुर्नभसोऽचलाः इति क्रोधसमात्मा तत्मापतन्तं महासुरम् दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् साक्षिप्त्वा तस्य वैपासं तं बबन्ध महासुरं तद्याजमाहिषं रूपं सोऽपिबद्धो महामृधे ततः सिंहो भवः सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एव सुपुरुषं देवी चिच्चेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं चकर्ष जगर्च च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम् ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमम् वपौ पुनः पुनश्चैव जघासारुणलोचना ननर्थचासुरः सोऽपि बलवीर्यमुदोत्थतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं वदोद्धूतमुखरागाकुलाक्षरम् देव्युवाच गर्ज गर्ज क्षणं मूढमधु यावत् पिबाम्यहम् मया त्वय्यतेऽत्रैव गर्जिष्यन्त्यासु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनवताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिश्रान्त एवासि देव्या वीर्येण संवृतः अर्धनिश्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरच्छित्त्वा निपातितः ततो काकाकृतं सर्वं दैत्यसैन्यं ननास तत् प्रकर्षं च परं जग्मुः सकला देवतागणाः तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननतुश्चाप्सरो गणाः ॐ कालाभ्राभां कटाक्षैरविकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृतां सेविकां सिद्धिकामैः ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टवु प्रणतिरम्रविरोधरां स वाग्भिप्रकर्षपुलकोत्कमकाचारुदेखाः देव्या यया तमिदं जगदात्मसख्या
निःशेष देवगणशक्तिसमूहमूर्त्या तामम्बिकामखिल देवमहर्षिपूज्यां भक्त्या नतास्मभिदधातु शुभानि सा नः यस्या प्रभावमतुलं भगवानन्तो ब्रह्माहरस्य न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नता स्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाघवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणाधिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्नग्नायसे हरिहरादिभिरप्यपार सर्वाश्रयाखिलमिदं जगदं सभूतमव्याकृता कि परमा प्रकृतिस्त्वमाद्य यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाकासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनयतेन्द्रियतत्पसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुमलर्गजुषां निधानमुद्गीतरम्यपदपाठवतां च साम्नाम् देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवि विदिताखिल शास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारि हृदयैककृताधिवासा गौरी त्वमेव शशि मौलिकृतप्रतिष्ठा ईशः सखा सममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रकृतमात्तरुषा तथापि वक्त्रं विलोक्य सकसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराल मुच्यच्च साङ्कसदृशच्च वियन्न सत्यक प्राणान् मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यतस्तमेतन्नीतं बलं सुविबलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निभृतात्मज भृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि तदैव कर्माण्यत्यादृत प्रतिदिनं स्तुतिकरोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता करसे भीतिमशेषजं तो स्पष्टैः स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःखभयकारिणि कात्पदन्या सर्वोपकारकरणाय सदार्द्रचित्ता जगतुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिकं यदिवं प्रयान्तु मत्वेति नूनमकितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि किशिष्टभूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः शूलाग्रकान्तिनिवकेन दृशोऽसुराणां यन्नागता विलयमंसुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तदैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृ श्रुतदेव पराक्रमाणां वैरिष्वपि प्रकटयैव तया त्वयेत्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिपुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि
त्रैलोक्यमेतदखिलं विपुनासनेन त्रातं त्वया समरमूर्तनितेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तमस्माकमुन्मत्तसुरारिभवं नमस्ते। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन न पाहि चापज्जानिस्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तदेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मां तदा भुवम् खड्गशूलगदादीनि यानि चाष्टानि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या नमस्ते सिरसै दिव्यै धूपैस्तु धूपिता प्राकप्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी संस्मृता त्वं नो हिंसेथा परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य वित्तर्थि विभवैर्धनधारादिसम्पदां वृद्धये स्मत्प्रसन्नात्वं भवेदा सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तदेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् समुद्भूता यदाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। ह्रीं ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्ठुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानं घण्टाशूलफलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जैर्दधतीं घनान्तविलसत्सीतां सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च कृता मदबलाश्चयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवं कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव वमनर्थं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः कृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां तयास्माकं वरो दत्ता यदा पस्नुस्नुताखिलाः भवतां नाशयिष्यामि तक्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं यग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः
नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनित्यभिधीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृष्णमेतत् व्याप्य स्थिता जगत्। नमस्तस्यै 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 नमो नमः। सुतासुरैर्पूर्वमभीष्टसंशया तथा सुरेन्द्रेण दिनेषु सेविता। करोतु सा नः शुभकेतुरीश्वरी शुभानि भद्राण्यभिगन्तु चापदः। या साम्प्रतं चोत्ततदैत्यतापितैरस्वाभिरीशा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमप्याययोतो ये जाह्नव्यानुपनन्दना। सा ब्रवीतान् सुरान् शुभ्रूर्भवद्भिस्तूयतेऽत्र का। शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा। स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः। शरीरकोशाद्यत्तस्या पार्वत्या निष्ठुताम्बिका। कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती। कालिकेति समाख्याता हिमाचलकृताष्टया।
ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्तेऽस्ति महाराज भासयन्ति हिमाचलं नैव कादृक्पचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वरा श्रीरत्नमति चाद्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैतेन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतस्तमानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैष्टवाखयः विमानं हंस संयुक्तमेतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेदसोद्भुतं निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जिल्किनीं ददौ चाब्दिर्मालामम्लानपङ्कजां छत्रं ते वारुणङ्गेके काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम सिद्धिरीसत्त्वया कृता आसस्तलिलराजस्य भ्रातुस्तव परिग्रहे शुम्भश्चाब्दिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते श्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः सतता चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाप्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां ततः प्राकस्तक्ष्णं मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारि स यदाकशृणुत्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपास्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वस्यान्यशेषतः तथैव गजरत्नं च कृत्वा देवेन्द्रवाहनं क्षीरोदमदनोद्भूतमश्वरत्नं ममामरैः उच्चैश्रवसंज्ञं तत्प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतां त्वां देवि लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरुविक्रमं भजत्वं चञ्चलापाङ्गि रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्वा समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा येदं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत्कृति ज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां चित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मैवं त्वं देहि ब्रूहि ममाकृतः त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे निशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवि किं पुनः स्त्री त्वमेकिका इन्द्राद्या सकला देवास्तुर्येषां न संयुगे
शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखम् सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत् ॐ नागाधीश्वरविष्टरां फणिपुणोत्तं सोरुरत्नावळी भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्थचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये ॐ ऋषिरुवाच इत्याकन्यवचो देव्या सदूतो वर्षपूरितः समाचष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट् ततः सक्रोधप्रागदैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशु त्वं ससैन्यपरिवारितः तामानयबलात् दुष्टां केशाकर्षणविह्वलां तत्परित्राणतः कश्चित् यदि वोत्तिष्ठते परः स गन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्तस्त्रीघ्रं स दैत्यो धूम्रलोचनः वृतश्रस्यासकष्टानामसुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्छैप्रियाकीति मूलं शुम्भनिशुम्भयोः न चेत्प्रीत्याद्यभवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलाम् युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम् ऋषिरुवाच इत्युक्तस्तोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्मसाच्चकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरस्वथैः ततोऽधुतसटक्कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहनः काञ्चित्करप्रकारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स जघानमहासुरान् केषाञ्चित् पाटयामास नखैकोष्ठानि केसरी तथा तलप्रकारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसकृतास्तेन तथा परे पपोच रुधिरं कोष्ठादन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निगतं धूम्रलोचनं बलं चक्षयितं कृष्णं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डो महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्व बद्ध्वा वा यदि वत्संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् ॐ ध्यायेयं रत्नपीठे सुखकलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिसकलधरां वल्लकीं वादयन्तीं कल्घाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालाम् ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्या चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यदायुधाः तदृशुस्ते ततो देवीमीषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासि धरास्तथान्ये तत्समीपगाः ततः कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनं मषीवर्णमभूत्तदा
भ्रुकुटीकुटिलात्तस्या ललाटफलकाद्धृतं काळीकराळवदना विनिष्क्रान्तासिफासिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपिचर्मपरीथाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तत्फलं पार्ष्णिग्राकाङ्कुशग्राहियोधघण्टासमन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यतिभैरवम् एकं जग्राककेशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमुपोथयत् तैर्मुक्तानि च षष्ठाणि महाष्टानि तथासुरैः मुखेन जग्राकरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्थापक्षयच्चान्यांश्चाताडयत्तदा असिना निकता केचित् खट्वान् घटाडिताः जग्मुर्विनाशमसुरा दन्ताग्रापि कदास्तदा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डोऽभिदुद्रावतां काळीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डक्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखं व्यभुर्यथार्कबिम्बानि सुबहूनि घनोदरं ततो जघासातिरुषा भीमं भैरवनादिनी काळीकराळवक्त्रान्त दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमथावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽप्यथावत्तां दृष्ट्वा चण्डं निपातितं तमप्यपातयद्भूमौ सा खड्गापि कथं वृषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काळी च गृहीत्वा मुण्डमेव च प्राक्प्रचण्डाट्टहासमिष्टमभ्येत्य चण्डिकां मया तवात्रोपकृतौ चण्डमुण्डो महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डो महासुरौ उवाच काळीं कल्याणी ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुश बाणचापकस्तां पाणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम् ॐ ऋषिरुवाच चण्डे च निहिते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीनचेताः शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः आद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तः स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादौ गृधा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञयात्परिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनैः पूरयामास धरणी गगनान्तरं ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबुन्धयत् धनुर्जा सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैर्काली जिह्वे विस्तारितानना तं निनादमुपस्तुत्य दैत्यसैन्यैश्चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिताः
एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुरुविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां जयुः यस्य देवस्य यद्रूपं यथा भूषणवादनं तद्वदेव तच्छक्तिरसुरां योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाकिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा सार्ङ्ग खड्गहस्ताभ्युपाययौ यज्ञवाराकमतुलं रूपं याभिव्रतो हरेः शक्तिसाप्याययौ तत्र वाराकीं बिभ्रती तनुं नारसिंहेनुसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः वज्रकस्था तथैवैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्थाभिरीशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याकचण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवासकनिनादिनी सा चाकधूम्रजटिलमीशानमपराजिता दोतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः भ्रूभिशुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवा सन्तुर्भविर्भुजः योऽयं प्रयात पातालं यदि जीवितुमिच्छथ बलावलेपादतच्चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवाः पिसितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूती लोकेऽस्मिन् सतः साख्यातिमागता तेऽपि स्तुत्वा वचो देव्या सर्वाख्यातं महासुराः अमर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रेसरस्तदृष्टिभिः ववर्षुरुद्धतामर्षास्तां देवीममरारयः सा च तान् प्रहितान् बाणान् चूलशक्तिपरश्वधान् चिच्चेदलीलयात्मा ततरुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथितांश्चारीन् दुर्गती व्यचरत्तदा कमण्डलुजलाक्षेपहतवीर्यान् खतौजसः ब्रह्माणि चाकरोच्चत्रून् येन स्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघानकौमारी तथा शक्त्यादिकोपना ऐन्द्रीकुलिशपातेन शतसो दैत्यदानवाः पेतुर्विदारिता पृथ्व्यां रुधिरौघप्रवर्षिणः तुण्डप्रकारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराकमूर्त्यान्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान् नारसिंही चचाराजौ नादापूर्णदिगम्बरा चण्डाट्टकासैरसुरा शिवदूत्यभिदूषिताः हेतुपृथिव्यां पतितांस्तांश्च कातातसा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाप्युपायैर्विविधैर्निसुर्देवारिसैनिकाः पलायनपरां दृष्ट्वा दैत्यान् मातृगणार्थितान् योद्धुमव्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यथा भूमौ पतत्यस्य सशरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युधे स गदा पाणिरिन्द्रसख्या महासुरः
ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिसेनाकतस्यासु बहुशुष्टावशोणितं समुत्थस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तेजापीयुतुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाहरक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनं चिक्रेणाभिजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुधिरस्तावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्या कतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वैरक्तौघस्तेन सञ्चततोऽसुराः तैश्चासुरासुं सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राहसत्परा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मत्स्यस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यक्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न सोत्सत्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वाजघानादगदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदापातोल्पिकामपि तस्या हतस्य देहात् तु बहुसुष्टावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः तांश्च खादात चामुण्डा पपौ तस्य सशोणितं देवी शूलेन वज्रेण बाणैरसिभिर्दृष्टिभिः जघानरक्तबीजं तं चामुण्डापीतशोणितं सपपातमही पृष्ठे शस्तसङ्घसमाखतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुश्चिदसा नृप तेषां मातृगणो जाता ननद्धा शृङ्मदोत्थतः ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पासाङ्कुशौ च वरदां निजबाकुदण्डैः बिभ्राणमिन्दुसकलाभरणं त्रिनेत्रमर्धाम्बिके समनिसं वपुराष्टयामि ॐ राज उवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्या चरितमाहात्म्यं रक्तबीजवधाष्टितं भूयश्चेष्टाम्यहं स्तोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भस्य हतेष्यन्वेषु चाकवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽधमुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्तष्टौष्टपुटा क्रुद्धा हन्तुं देवीमुपाययुः आजगाम महावीर्यः शुम्भोऽपि स्वलैर्हृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धन्तु मातृभिः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः छिच्चेदास्ताञ्चरास्ताभ्यां चण्डिका स्वसरोत्करैः ताडयामास चाङ्गेषु षष्ठैर्घैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडन्मूर्तिसिंहं देव्या वाकनमुत्तमं ताडिते वाकने देवी क्षुरप्रेणासिमुत्तमं
निशुम्भश्चासु चिच्छेद चर्म चाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गतां कोपाद्मातो निशुम्भोदशूलं जग्राकदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् अविद्यातगदां सोऽभिचिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्ममागता ततः परशुहस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्ध प्रययौ हन्तुमम्बिकां सरधस्तस्तथाचुच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरुतलैर्व्याप्याशेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकारातीव दुस्सहं पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजो वधविधायिना ततः सिंहो महानादैश्चाजिते महामदैः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः अट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ दुरात्मं तिष्ठतिष्ठेति व्याजकाराम्बिका यदा तदा जयत्यभिहितं देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा हायां तीवन्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिस्वनो घोरो जितवानवनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् छिच्चेदस्वसरैरुग्रैः शतशोधसकष्टसख ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतम् सतताभिगतो भूमौ मूर्छितो निपपातक ततो निशुम्भसम्प्राप्य चेतनामात्तकार्मुकः आजघानसरे देवीं कालीं केसरिणं तथा पुनश्चक्रत्वा बाहूनामयुतं धनुजेश्वरः चक्रायुधेन जितितश्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी छिच्चेदतानि चक्राणि स्वसरैः सायकांशतान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वैकन्तुं दैत्यसेना समावृतः तस्या पतत एवासु गदां छिच्चेद चण्डिका खड्गेन सितधारेण स च शूलं समाददे शूलकस्तं तमायान्तं निशुम्भममरार्दनं हृदि विव्यातशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निष्ठितोपरः महाबलो महावीर्यः तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रकस्य स्वनवर्ततः शिरच्छिच्छेद खड्गेन ततो सावपतद्भुवि ततः सिंहश्च खादोग्रं दंष्टाक्षुण्णशिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेषुर्महासुराः ब्रह्माणी मन्त्रभूतेन तो ये नान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाकृताः वज्रेण चेन्द्रीहस्ताग्रमुक्तेन तथा परे केचिद्विनेसुरसुरा केचिन्नष्टा महाकवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ॐ उत्तप्तहेमरुचिरां रविचन्द्रवह्निनेत्रां धनुस्सरयुताङ्कुशपाशशूलं रम्रैर्भुजैश्च तततीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम् ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेपाद्दुष्टे त्वं मा दुर्गे गर्वमावह
अन्यासां बलमाश्रित्य युध्यसे यातिमानिनी। देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विसन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनो जग्मुरेकैवासीत् तदाम्बिका देव्युवाच अहं विभूत्या बहुभिरिह रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं शरवर्षैः षष्ठैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूय सर्वलोकभयङ्करम् दिव्याण्यष्टानि शतसो मुमुचे यान्यथाम्बिका पपञ्चतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चाष्टानि दिव्यानि परमेश्वरी पपञ्चलीलयैवोग्र हुङ्कारोच्चारणादिभिः ततः सरसतैर्देवी माच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः तस्या पतत एवासु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैस्थितैर्बाणैः चर्मचार्ककरामलम् हताः तदा दैत्यछिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तदापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रकाराभिगतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रघुक्रोच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युधे तेन चण्डिका नियुद्धं के तदा दैत्यचण्डिका च परस्परं चक्रतु प्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सख उत्पात्य भ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि स गतासु पपातोऽद्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथ्वीं साप्तिद्वीपां स पर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगस्वास्थ्यमतीवाप निर्मलं चाभवन्नभः उत्पातमेघाः शूल्काये प्रागा संस्थे समं जयुः सरितो मार्गवाहिन्यस्तदा संस्तत्र पातिते ततो देवगणा सर्वे हर्षनिर्भरमानसाः बभूवुर्निगते तस्मिन् गन्धर्वा ललितं जगुः अवादयंस्तदैवान्ये ननुतुश्चाप्सरोगणाः बहु पुण्यास्तथा वाता सुप्रभो भूद्दिवाकरः जज्ज्वलुश्चाग्नयुश्चान्ता सान्ता दिग्जनितस्वनाः ॐ बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशाभीतिकरां प्रभजे भुवनेशीम् ॐ ऋषिरुवाच देव्या कते तत्र महासुरेन्द्रे सेन्द्रासुरावन्निपुरोगमास्तां कात्यायनीं तुष्टुरिष्टलाभात् विकासिवक्त्राब्जविकासिताशाः देवि प्रपन्नात्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतदाप्यायते कृत्स्नमलङ्घ्य वीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्
त्वं वै प्रसन्ना भुविमुक्तिहेतुः। विद्याः समस्तास्तव देवि भेदाः श्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्यव्य परापरोक्तिः। सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतये का वा भवन्तु परमोक्तयः। सर्वस्य बुद्धिरूपेण जनस्य कृति संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तुते। कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्यो परतो शक्ते नारायणि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिकरे देवि नारायणि नमोऽस्तुते। हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणि कौशाम्भक्षरिके देवि नारायणि नमोऽस्तुते। त्रिशूलचन्द्राहिधरे महावृषभवाहिनि माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते। मयूरकुक्कुटवृते महाशक्तिधरे अनघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते। शङ्खचक्रगदासार्ङ्गगृहीतपरमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तुते। गृहीतोग्रमहाचक्रे दंष्टोद्धृतवसुन्धरे वराकरूपिणि शिवे नारायणि नमोऽस्तुते। नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते। किरीटिनि महावज्रे सकष्टनयनोज्ज्वले वृत्रप्राणकरे चैन्द्रि नारायणि नमोऽस्तुते। शिवदूती स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते। दंष्टाकराळवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते। लक्ष्मीलज्जे महाविद्ये श्रद्धे पृष्ठिस्त्वथे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तुते। मेधे सरस्वतिवरे भूतिभाप्रपितामसि नीते त्वं प्रसीदेशे नारायणि नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तुते। एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते। ज्वालाकराळमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नोर्भीते भद्रकाळि नमोऽस्तुते। हिनस्ति दैत्यतेजांसि स्वनेनापूर्यया जगत् सा घण्टा पातु नो देवि पापेभ्यो नः सुतानिव। असुरासृग्वसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयं। रोगानशेषानवगंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ख्यासरितां प्रयान्ति। एतत्कृतं यत्कथनं त्वयाद्य धर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या। विद्यासु शास्त्रेषु विवेकदीपे स्वाद्येषु वाक्येषु चकात्वदन्या। मम त्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वं। रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोधस्सु बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वं। विश्वेश्वरि त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं। विश्वेशवन्द्या भवती भवन्ति विश्वाष्ट्याये त्वयि भक्तिनम्राः। देवि प्रसीद परिपालय नोर्भीतेर्नित्यं यथा सुरवधा दधुनैव सद्यः। पापानि सर्वजगतां प्रशमं नयासु उत्पातपाकजनितान् समूहोपसर्गान्। प्रणतानां प्रसीद त्वं देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव। देव्युवाच वरदाकं सुरगणा वरं यन्मनसेच्छथ तं वृणुध्वं प्रयच्छामि जगतामुपकारकं।
देवा ऊचुः सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मद्वैरिविनाशनं। देव्युवाच वैवस्वतेन्दरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्या उत्स्पश्चेते महासुरौ। नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नासयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान्। रक्तानन्ता भविष्यन्ति दाडिमी कुसुमोपमाः ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः तुवन्तो व्याकरिष्यन्ति सततं रक्तदन्तिकां। भूयश्च शतवार्षिक्ष्यामनावृष्यामनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययोनिज। ततस्य तेन नेत्राणां निरीक्षिष्यामि यन्मुनि कीर्तयिष्यन्ति मनुजा शताक्षीमिति मां ततः ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः भरिष्यामि सुरासाकैरावृष्टेः प्राणधारकैः। शाकम्भरीति विख्यातिं तदा यस्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं। दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति। पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात्। तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः। भीमादेवीति विख्यातं तन्मे नाम भविष्यति। यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्येयषट्पदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरम्। भ्रामरीति च मान् लोकास्तदा स्तोष्यन्ति सर्वतः। इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यतिसंशयम्। ॐ विद्युत्तामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद्दस्ताभिरासेवितां हस्तैश्चक्रगदाशिखेटविशिखांश्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्युवाच येभिस्तवैश्च मान्नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्यसंशयम्। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः स्त्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं। शत्रुतो न भयं तस्य दस्युतो वा न राजतः न षष्ठानलतो यौघात् कदाचित् सम्भविष्यति। तस्मान्ममैन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्यैनं हि तत्। उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम। यत्रैतत् पठ्यते संयजिज्ञमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं। बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतच्चरितमुच्चार्यं श्राव्यमेव च। जानता जानता वापि बलिपूजां तथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं। शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा विनुर्मुक्तो धनधान्यसुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। स्तुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः। पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। रिपवः संशयं यान्ति कल्याणं चोपपद्यते। नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वतां। शान्तिकर्मणि सर्वत्र तथा तु स्वप्नदर्शने। ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम।
उपसर्गाशमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नुबृतृष्णं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनाद्देवनाशनं सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च गन्धदीपोस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृत्सु चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः धस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आघूर्णितो वा वातेन स्थितः पोते महार्णवे पतस्सु चापि शस्त्रेषु सङ्ग्रामे पृषदारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावा सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्कास्त्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैश्चाश्च देव्या निहते शुम्भे देवरिपो युधि जगद्विध्वंसिनि तस्मिन् महोघ्रेतुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपजगतः परिपालनं तयैतन्मोक्ष्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा रुद्धिं प्रयच्छति व्याप्तं तदैतत्सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश मतिं धर्मे गतिं शुभाम् ॐ बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशकराभीतिर्धारयन्तीं शिवां भजे ॐ ऋषिरुवाच एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोक्ष्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता चैव नृणां भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरतस्तनराधिपः प्रणिपत्य महाभागं तं ऋषिं संसितव्रतं निर्विण्णोतिमवत्वेन राज्यापकरणेन च जगामः सद्यस्तपसे स वैश्यो महामुने सन्दर्शनार्थमम्बाया नदी पुलिनसंस्थितः स च वैश्यस्तपस्तेपे देवी सुप्तं परञ्जपन् तौ तस्मिन् पुलिने देव्या कृत्वा मूर्तिमहीमयीम् अर्हणां चक्रतुस्तस्या पुष्पधूपाग्नितर्पणैः निराकारो यताकारो तन्मनस्कौ समाहितौ
ततु तुस्तौ बलिञ्चैव निजगात्रा सुगुक्षितम् एवं समाराधयतो स्त्रिभिर्परिचर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राकचण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दना मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्कण्डेय उवाच ततो वव्रेणुपो राज्यमविभ्रंशन्यजन्मनि अत्रैव च निजं राज्यम् अथ शत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञसङ्गविच्युतिकारकम् देव्युवाच कल्पैरहोभिर्नृपते सम्राज्यं प्राप्स्यते भवान् हत्वा रिपूनः स्खलितं तव तत्र भविष्यति ऋतस्य भूयः सम्प्राप्य जन्मदेवाद्विवस्ततः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्य त्वया यस्य वरस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति तत्पातयोर्देवी यथाभिलषितं वरं बभूवान्तर्पिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरधक्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः एवं देव्या वरं लब्ध्वा सुरधक्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः क्लीं ॐ